किंच ऐतदात्म्यमिदं सर्वमिति चेतनमिश्रं प्रपञ्चम् इदं सर्वमिति निर्दिश्य तस्यैष आत्मा इति प्रतिपादितम्। इतः परं देहवाचि शब्देषु देहि पर्यंत अभिधानम् इष्टम्। देहवाचि शब्देषु देहिवाचित्वम् इष्टम् तद् उपपादयति। तत्र आकृत्यधिकरणन्यायः सञ्चार्यते। ऐतदात्म्यमिदं सर्वम् इति श्रुतिः। तत्र सर्वमित्रेण चेतनमिश्रितं जगत् उच्यते। सर्वं चेतनमिश्रितं जगत् निर्दिश्य ऐतदात्म्यम् इत्युक्तम्। भगवदात्मकत्वम् उक्तम्। तस्य चेतनमिश्रितस्य जगतः एषः सच्छब्दवाच्यः आत्मा इति प्रतिपादितम्। तथा च सर्वस्यापि जगतः ब्रह्म यतः आत्मा ततः सर्वमपि ब्रह्मणः शरीरमिति लब्धं वर्तते। ऐतदात्म्यम् इदं सर्वम् इत्यनेन सर्वं प्रति भगवतः आत्मत्वे कथिते सर्वं भगवच्छरीरमिति लभ्यते तुल्यवित्तिवेदिते। तत्र श्रुत्यन्तराण्यपि सन्ति। अन्तःप्रविष्टः शास्त्राजनानां सर्वात्मा यः पृथिव्यां तिष्ठन् पृथिव्या अन्तरः। अत्र श्रुतौ अचेतनपदार्थः भगवच्छरीरमिति प्रतिपाद्यते। एवम् आरभ्य यात्मनितिष्ठन् आत्मनोऽन्तरः यमात्मा न वेद इति पर्यन्तं बृहदारण्यके अन्तर्यामि ब्राह्मणे तेन किं ज्ञायते? सर्वे पदार्थाः आत्मपर्यन्ताः भगवच्छरीरभूताः इति ज्ञायते। यः पृथिवीमन्तरे सञ्चरन् यस्य पृथिवी शरीरम् इति सुबालोपनिषदि अपि पृथिवी प्रभृतिषु भगवच्छरीरत्वं प्रतिपाद्य योक्षणमन्तरे सञ्चरन् इति अक्षरशब्दवाच्यस्य चित्समष्टेः अक्षरशब्दवाच्यायाः चित्समष्टेः भगवच्छरीरत्वं प्रतिपादितम्। अक्षरशब्दस्य चित्समष्टिः इत्यर्थः। चित्समष्टि परस्य अक्षरशब्दस्य किमर्थमत्र निर्देशः इति चेत् चेतनस्यापि भगवच्छरीरत्वं तत्र उक्तम् इत्येतत्। एष सर्वभूतान्तरात्मा अपहतपात्मा दिव्यो देवः एको नारायणः। तत्र अपहतपात्मा इति सुबालोपनिषदि उक्तम्। अन्तर्याम्यमृतः इत्युक्तम् अन्तर्यामि ब्राह्मणः। उभयत्रापि विवक्षितः अर्थः एक एव। तत्र तत्र तिष्ठन्नपि भगवान् तद् स्थितिप्रयुक्त दोषभाक् न भवति। अमृतः अपहतपात्मा इति शब्दद्वयं तदेव प्रतिपादयति। एवञ्च भगवान् सर्वस्य आत्मा सर्वं वस्तु भगवच्छरीरमिति प्रतिपादनेन सर्वे शब्दाः अचेतनवाचिनः अपि भवन्तः तद् अपृथक् सिद्ध चेतनद्वारा भगवत्पर्यन्त
अभिधायिनः भवन्ति। इदम् आकृत्य अधिकरणसिद्धम्। 4-15 रात्राः देवत्वं गच्छन्ति। 4-15 रात्राः इति उक्त्वा तदनन्तरं कानिचन वाक्यानि सन्ति। तदनन्तरं देवत्वं गच्छन्ति तस्य अस्माकं 15 रात्राः इत्यत्र विचारः नास्ति। देवत्वं गच्छन्ति इत्यत्र विचारः। यदि देवादिशब्दाः शरीरमात्रपराः, यदि देवादिशब्दाः शरीरमात्रे पर्यवस्यन्ति तर्हि देवं गच्छन्ति इति किल वक्तव्यम्। देवत्वं गच्छन्ति इति किल उक्तम्। अतः देवशब्दः शरीरपर्यन्त अभिधायी। देवत्वशब्दः शरीरपरः। शरीरिणः असाधारणो धर्मः शरीरमेव। शरीरस्य शरीरं प्रति प्रकारत्वात् प्रकारवाचिनां शब्दानां प्रकारिण्येव पर्यवसानम्। एवञ्च शरीरवाचकाः शब्दाः शरीरेण पर्यवस्यन्ति। तत्र 4-15 रात्राः इति पूर्णं वाक्यं दर्पणे वर्तते। चतुप्रकाशिकायां तस्य व्याख्यानं नास्ति। अनपेक्षितत्वात् न कृतम्। अपेक्षितांशः देवत्वं गच्छन्ति इति तस्य व्याख्यानमस्ति कृतम्। प्रकारवाचकाः शब्दाः प्रकारिपर्यन्त अभिधायिनः। तत्र उदाहरणम् उच्यते, प्रकारो नाम इदमित्थमिति प्रतीयमाने वस्तुनि इत्थमिति प्रतीयमानः अंशः। थमोः प्रकारवाच्यत्वम् इष्टम्। इदमित्थमिति हि सर्वा प्रतीतिः। तत्र प्रतीयमानः यः धर्मी तस्मिन् धर्मिणि इत्थमिति प्रतीयमानः अंशः प्रकारः भवति। तस्य प्रकारस्य प्रकारीभूतवस्तुपेक्षत्वं वर्तते। प्रकारभूतपदार्थः प्रकारीभूतं वस्तु अपेक्ष्य तिष्ठति। न हि घटं विना घटत्वस्य स्थितिः। एवञ्च घटत्वस्य प्रतीतिः घटसापेक्षा वर्तते। तत्प्रतीतेः तदपेक्षत्वात् घटम् अपेक्ष्य घटत्वस्य प्रतीतिः। यतः घटत्वं घटापेक्षं वर्तते। एवञ्च घटत्वप्रतीतेः घटापेक्षत्वात् घटत्वप्रतीतिः घटे पर्यवस्यते। नाम घटत्वस्य प्रतीतिः अपेक्षिता चेत् तत्र प्रकारभूतः पदार्थः भूत्वादिः प्रकारीभूतं वस्तु अपेक्षते। अपेक्षते इत्यस्य कोऽर्थः तदधीनस्वरूपस्थितिकत्वं। तदधीनस्वरूपस्थितिकत्वं वर्तते इति कृत्वा अस्य या प्रतीतिः गोत्वस्य सा प्रतीतिः धर्म्यपेक्षा वर्तते। सा प्रतीतिः धर्म्यपेक्षा वर्तते इति कृत्वा तस्मिन्नेव पर्यवसानं युक्तम्। धर्मिण्येव पर्यवसानं युक्तम् इति। तत्र कश्चित् प्रश्नः, प्रकारस्य प्रतीतिः धर्मिणि पर्यवस्यति कुतः उच्यते इति चेत्
धर्मस्य ज्ञानं सर्वथा धर्मज्ञाने पर्यवस्यति इति को नियमः। धर्मस्तावत् धर्म्यपेक्षस्वरूपस्थितिकः भवतु तावता धर्मस्य ज्ञानं भवति चेत् धर्मज्ञानं भवति कुतः? देवदत्तः यज्ञदत्तस्य पुत्रः इति कृत्वा देवदत्तस्य ज्ञानं सर्वदा यज्ञदत्तज्ञानसापेक्षम् इति कथं वक्तुं शक्यते? यज्ञदत्तज्ञाने पर्यवस्यति इति कथं वक्तुं शक्यते? प्रश्नः ज्ञायते वा? चेत् स्वरूपकाशिकायां उक्तं यथावस्थितप्रतीतेः। यथावस्थितप्रतीतिर्नाम गोत्वस्य तत्त्वेन प्रतीतिः गोज्ञानापेक्षं वर्तते। यतः गोत्वम् इत्यस्य अर्थः एव गोवृत्तिः। अतः गोत्वज्ञानं गोज्ञानं विना न भवति इति कृत्वा अयं विषयः शक्तिवादे अत्र भट्टः इत्यारभ्य परिशिष्टकाण्डे उक्तः वर्तते। एवञ्च गोत्वं यथावस्थिततया ज्ञातव्यं चेत् गोज्ञानापेक्षं वर्तते इति तत्प्रतीतेः तदपेक्षत्वात् तस्मिन्नेव पर्यवसानं युक्तमिति तस्य प्रतिपादको विशेषः तस्मिन्नेव पर्यवसितः। अत एव गौरश्वो मनुष्यः इति प्रकारभूत आकृतिवाचनशब्दः प्रकारिणि पिण्डे पर्यवस्यन्तः इति पाठः वर्तते। पर्यवस्यन्तः इति पाठः वर्तते। पिण्डे पर्यवस्यन्तः पिण्डस्यापि चेतनशरीरत्वेन चेतनप्रकारत्वात् चेतने पर्यवसानं भवति। सः चेतनोऽपि परमात्मप्रकारः इति कृत्वा परमात्मनि पर्यवसानं युक्तमिति कृत्वा आकृतिवाची शब्दः परमात्मपर्यन्तम् अभिदधाति। सर्वे शब्दाः परमात्मवाचका एव। तत्र मुख्यवृत्त्या परमात्मवाचका एव इति कृत्वा परमात्मवाच्यशब्देन सामानाधिकरण्यं मुख्यमेव भवति तत्त्वमसि इत्यत्र इति अत्र सामानाधिकरण्यस्य मुख्यत्वं प्रतिपादितम्। ननु खण्डो गौः खण्डशुक्लः इति जातिगुणवाचिनः एव पदानां द्रव्यवाचिपदैः सह सामानाधिकरण्यं दृष्टम्। द्रव्याणां तु द्रव्यान्तरप्रकारत्वे मत्वर्थीयप्रत्ययः दृष्टः। यथा दण्डीकुण्डली इति उक्तं प्रकारवाचिनां शब्दानां प्रकारिण्येव पर्यवसानं न्याय्यम्। अतः शरीरवाचकाः शब्दाः शरीरपर्यन्तम् अभिदधति। सर्वे शब्दाः भगवत्पर्यन्तं मुख्यतयैव अभिदधति इति पूर्वमुक्तम्। अत्र इदानीं प्रश्नः क्रियते खण्डो गौः इति प्रयोगः वर्तते। जातिवाचकशब्दः गोशब्दः। जातिवाचकस्य गोशब्दस्य व्यक्तिपर्यन्तम् अभिधानं दृष्टम्। गोत्ववाचकस्य गोशब्दस्य व्यक्तिपर्यन्तम् अभिधानं दृष्टम्। अत एव सामानाधिकरण्यं भवति खण्डो गौः। खण्डशुक्लः इत्यत्र गुणवाचकस्य शुक्लशब्दस्य व्यक्तिपर्यन्तम् अभिधायकत्वं दृष्टम्। तथा च जातिवाचकशब्दः गुणवाचकशब्दः द्रव्यप्रकारत्वेन स्वार्थं यदा बोधयति तदानीं सामानाधिकरण्यं भवति। गोत्ववाचकशब्दः गोशब्दः खण्डशब्देन सामानाधिकरण्यं भजते यदि
यदि खंडं प्रति स्वार्थस्य प्रकारतया अविधायकत्वं तस्य पदस्य इष्टम्। गोपदस्य अर्थः गोत्रं, तदर्थस्य द्रव्यं प्रति खंडं प्रति प्रकारतया भानं यदा इष्टं तदानीं जातिवाचकशब्दस्य व्यक्तिवाचकशब्दस्य सामानाधिकरण्यं दृश्यते। तथैव गुणवाचकशब्दस्य द्रव्यवाचकशब्दस्य च सामानाधिकरण्यं दृश्यते। सामानाधिकरण्यं दृश्यते यदा तस्य अर्थस्य द्रव्यं प्रति प्रकारत्वेन भानम् इष्टम्। द्रव्यवाचकशब्दस्य स्वार्थं द्रव्यं प्रति द्रव्यवाचकशब्दः यदा स्वार्थं द्रव्यं द्रव्यान्तरं प्रति प्रकारत्वेन अभिदधाति तदानीं तु मत्वर्थी प्रत्ययः एव भवति। तदानीं सामानाधिकरण्यं नास्ति। सामानाधिकरण्यं समानविभक्तिः प्रेषयति। द्रव्यवाचकशब्दः स्वार्थस्य द्रव्यस्य द्रव्यान्तरं प्रति प्रकारतया यदा अभिधायको भवति तदानीं किं भवति? तत्वर्थीयप्रत्यय सापेक्षता भवति। दण्डी कुण्डली वासस्वी इत्यादौ तथा दृष्टम्। तत्र मत्वर्थीयप्रत्ययः इति एवञ्च शरीरवाचकाः शब्दाः शरीरी पर्यन्त अभिधायिनः इति भवता उच्यते। तदयुक्तं शरीरवाचकशब्दानां शरीरिणं द्रव्यान्तरं प्रति शरीरी द्रव्यान्तरं प्रति स्वार्थस्य प्रकारतया भासकत्वे मत्वर्थीयप्रत्ययः अपेक्षितः भवति। एवञ्च गौः अश्वः मनुष्यः इत्यादि शब्दाः भगवत्पर्यन्तवाचकाः न भवन्ति। एते शब्दाः शरीरपर्यन्तमेव अभिदधति। शरीरं द्रव्यं तस्य द्रव्यस्य आत्मरूपद्रव्यान्तरं प्रति प्रकारत्वं यदा इष्टं तदानीं मत्वर्थीयप्रत्ययः अपेक्षितः। सुतरां तस्य जीवात्मनः परमात्मानं प्रति प्रकारतया भावयुक्तं तदानीं मत्वर्थीयप्रत्ययः अपेक्षितः एव। एवञ्च मत्वर्थीयप्रत्ययनिरपेक्षसामानाधिकरण्यं तावत् जातिगुणवाचक शब्दानामेव वर्तते। शरीरवाचकशब्दस्य नास्ति। शरीरवाचकशब्दस्य नास्ति। तेन किं चेत् विशेषणवाचकशब्दाः विशेष्यपर्यन्त अभिधायिनः इति सर्वत्र नास्ति। जातिगुणवाचकशब्दस्थले एव वर्तते। अन्येषां शब्दानां तथा नास्ति इति कृत्वा शरीरवाचकशब्दानां शरीरपर्यन्ताभिधायकत्वं मत्वर्थीयप्रत्ययेन विना नास्ति इति मुख्यम् अभिधानं तत्र नास्ति इति पूर्वपक्षः। समाधानम् उच्यते जातिर्वा गुणो वा द्रव्यं वा नैतेषु एकमेव सामानाधिकरण्ये प्रयोजकमिति वक्तुं न शक्यते। जातिवाचकत्वं शब्दस्य सामानाधिकरण्ये प्रयोजकम्। यदि
शब्दः जातिवाचकः भवति तदानीं तदर्थस्य द्रव्यान्तर प्रकारत्वेन भानं प्रति तद्वाचकशब्दस्य द्रव्यान्तरवाचकशब्दस्य च सामानाधिकरण्यं भवति इत्युच्यते चेत् गुणवाचकशब्दस्थले व्यभिचारः तत्र जातिवाचकत्वाभावेपि तद्वाचकशब्दस्य वत्वर्थीयप्रत्ययनिरपेक्षसामानाधिकरण्यं वर्तते। गुणवाचकत्वं वत्वर्थीयप्रत्ययनिरपेक्षसामानाधिकरण्ये प्रयोजनमित्युक्तौ जातिवाचकशब्दस्थले व्यभिचारः। अतः अन्योन्यस्मिन् व्यभिचारवारणार्थं यस्य पदार्थस्य कस्यचित् प्रकारतयैव सद्भावः तस्य तदपसत्स्थिति सिद्धि प्रतीतिभिः तद्वाचिनां शब्दानां स्वाभिधेय विशिष्ट द्रव्यवाचित्वात् धर्मांतर विशिष्ट द्रव्यवाचिना शब्देन सामानाधिकरण्यं युक्तमेव। एवं उच्यते यस्य पदार्थस्य कस्यचित् प्रकारतयैव सद्भावः जातिर्वा भवतु गुणो वा भवतु द्रव्यं वा भवतु यस्य पदार्थस्य जात्यादेः कस्यचित् प्रकारतयैव सद्भावः दण्डस्य कुण्डलस्य तथा नास्ति। दण्डकुण्डलादेः कस्यचित् पुरुषस्य प्रकारतयैव सद्भावः इति नास्ति। नैतैव यस्य पदार्थस्य कस्यचित् प्रकारतयैव सद्भावः कस्यचित् प्रकारतयैव सद्भावः तस्य तदपसत् सिद्धि स्थितिप्रतीतिभिः तत्र तदपसत् सिद्धिः नाम सत्ता सत्त्वं नाम प्रमाणसम्बन्धार्थत्वं प्रामाणिकत्वम् आकाशस्य कालस्य देशस्य घटस्य पटस्य सत्त्वं सिद्ध्यते। सत्त्वं प्रामाणिकत्वं स्थितिः नाम अनुवृत्तिः उत्तरकाल अनुवृत्तिः स्थितिः इत्युच्यते। प्रतीतिः नाम ज्ञानं तदपसत् स्थितिः तदपसत् सिद्धिः तदपसत् प्रतीतिः। एताभिः किं ज्ञायते तद्वाचिनां शब्दानां तादृश धर्मवाचिनां शब्दानां स्वाभिधेय विशिष्ट द्रव्यवाचित्वात् स्वाभिधेय विशिष्ट द्रव्यवाचित्वं सिद्ध्यते। तादृश धर्मवाचक शब्दस्य स्वाभिधेय धर्मविशिष्ट धर्मिवाचकत्वं स्वीक्रियते। तथा सति तस्य शब्दस्य स्वाभिधेय धर्मविशिष्ट धर्मिवाचकत्वात् धर्मांतर विशिष्ट तद्द्रव्यवाचक शब्देन साकं सामानाधिकरण्यं मुख्यमेव नीलम् उत्पलम् इत्युदाहरणम्। नीलत्व विशिष्ट द्रव्यवाचित्वं नीलशब्दस्य स्वीक्रियते। तस्य शब्दस्य उत्पलत्व विशिष्ट तद्द्रव्यवाचक पदेन साकं सामानाधिकरण्यं मुख्यं वर्तते। यतः नीलत्वं तद् द्रव्यं प्रति अपसत् सिद्धि स्थिति प्रतीतिकं वर्तते। नीलत्वस्य उत्पल अपसत् सिद्धिः वर्तते अपसत् स्थितिः वर्तते तदपसत् प्रतीतिः वर्तते तदपसत् प्रतीतिः वर्तते इति। एवञ्च एताभिः तदपसत् सिद्धिस्थिति प्रतीतिभिः नीलत्ववाचक शब्दः स्वाभिधेय विशिष्ट द्रव्य
वाची भवति, यतः वाची भवति, कुतः वाची भवति, अपृथक् स्थिति प्रतीतिभिः स्वाभिधेय धर्म विशिष्ट वाची भवति नीलशब्दः, यतो भवति ततः धर्मांतर विशिष्ट वाचिक वाची धर्म, ततः धर्मांतर विशिष्ट तद्द्रव्यवाची शब्देन साकं सामानाधिकरण्यं मुख्यमेव। स च धर्मः जातिर्वा गुणो वा द्रव्यं वा भवतु इत्यत्र निर्बन्धः नास्ति। यत्र पुनः पृथक् सिद्धस्य स्वनिष्ठस्यैव द्रव्यस्य कदाचित् क्वचित् द्रव्यान्तरप्रकारत्वम् इष्यते, तत्र मत्वर्थीय प्रत्ययः दण्डी इत्यत्र पृथक् सिद्धस्य दण्डस्य स्वनिष्ठस्यैव इत्यस्ति। स्वनिष्ठस्यैव द्रव्यस्य, स्वनिष्ठस्य इत्यस्य कोऽर्थः इत्येतत् पुरुषनिष्ठस्य इति नार्थः। स्वनिष्ठस्य इत्यत्र स्वनिष्ठस्यैव इत्यत्र पुरुष अनिष्ठत्वम् उच्यते। स्वनिष्ठत्वं नाम स्वतन्त्रस्य इत्यर्थः। स्वतन्त्रस्यैव तस्य द्रव्यस्य दण्डस्य द्रव्यस्य कदाचित् क्वचित् द्रव्यान्तरप्रकारत्वम् इष्यते। कदाचित् क्वचित् द्रव्यान्तरप्रकारत्वं, कदाचित् क्वचित् पुरुषरूप द्रव्यान्तरप्रकारत्वम् इष्यते, तत्र मत्वर्थीय प्रत्ययः भवति इति। अत्र श्रुतप्रकाशिकायां तदा अपृथक् सिद्ध्यस्थितिप्रतीतिभिः इत्यत्र प्रतीति शब्देन अपृथक् प्रतीतेः स्वतः प्राप्तत्वं विवक्षितम् इत्युक्तम्। प्रतीति शब्देन अपृथक् प्रतीतेः स्वतः प्राप्तत्वं विवक्षितम्। प्रकारतैक स्वभाव वस्तुवाच्य शब्दत्वं मत्वर्थीय प्रत्यय निरपेक्ष सामानाधिकरण्ये प्रयोजकम् इत्यर्थः इति लिखितम्। तत्र प्रतीति शब्देन अपृथक् प्रतीतेः स्वतः प्राप्तत्वं विवक्षितम् इति पङ्क्तिरस्ति। प्रतीति शब्देन अपृथक् प्रतीतेः स्वतः प्राप्तत्वं विवक्षितम् इत्यस्ति किल। अपृथक् प्रतीतेः स्वतः प्राप्तत्वम् इत्युक्ते औत्सर्गिकत्वं विवक्षितम् इत्यर्थः। धर्मस्य या प्रतीतिः सा धर्मे प्रतीति सहितैव भवति। धर्मस्य प्रतीतिः उत्सर्गतः धर्मी प्रतीत्या सहेव भवति इत्युक्तम्। उत्सर्गतः स्वतः प्राप्तत्वं विवक्षितम् इत्येतत् कदाचित् न भवत्यपि। कदाचित् आत्मानं विना देहस्य प्रतीतिः वर्तते। यद् अपृथक् सिद्धं तद् तदपृथक् प्रतीतिकम् इति उत्सर्गः। यत् अपृथक् सिद्धं तद् तदपृथक् प्रतीतिकम् इति उत्सर्गः। तेन देहात्मनोः विषये परस्परं कदाचित् पृथक् प्रतिपत्तिः भवति चेदपि न दोषः। उत्सर्गतः तथा उक्तमस्ति। शरीरत्वेन प्रकारत्वेन न भवति, आकारान्तरेण येन केनापि भवतु पृथक् प्रतिपत्तिः भवति वा न वा। अयं विषयः पूर्वं जिज्ञासाधिकरणे अस्माभिः विचारितः। एकैव सामग्री नास्ति, तत्र उभयोर्ग्रहणे एकैव सामग्री नास्ति। तत्र प्रश्नः अपि कृतः, तत्र कथं वक्तुं शक्यते तदेकप्रयोजनत्वं तदेकप्रकारत्वम् इति कथनकाले तदेकाश्रयत्वं तु वक्तुं शक्यते, तदेकप्रकारत्वं तत्प्रकारतैकस्वभावत्वं कथम् इति प्रश्नं विधाय तत्र समाधानम् उक्तम्। स्मर्यते वा? सर्वोपलम्बनीयभावात् प्रकारप्रकारभावो नास्ति इति सर्वोपलम्बनीयमे सामग्री भेदः वर्तते। अतः
सामग्रीभेदः वर्तते तत्र उक्तम्। अत्र तु स्वतः प्राप्तम् इति वदति शुद्धप्रकाशिका। शुद्धप्रकाशिका वर्तते तेन किम् आयाति यदा एका एव सामग्री तदानीं स्वतः प्राप्तत्वम् इति औत्सर्गिकम् इति कथनेन कदाचित् अपवादो भवति। भिन्नसामग्रीस्थले तथा नास्ति इत्यपि यत्र भिन्नसामग्रीवेद्यत्वं वर्तते तत्र तथा नास्ति चेदपि दोषः नास्ति इत्यर्थः। तदेवं परमात्मनः शरीरतया प्रकारत्वात् अचिद्विशिष्टजीवस्यापि जीवनुद्देश विशेषरूपाः अहं त्वमित्यादि शब्दाः परमात्मानमेव आचक्षते। तदेवं परमात्मनः शरीरतया तत्प्रकारत्वात् इति ग्रन्थः। किमुच्यते यथा अचेतनपदार्थाः परमात्मशरीरभूताः तथा जीवः अपि परमात्मशरीरभूतः। अचिद्विशिष्टः यः जीवः सः परमात्मनः शरीरत्वेन तत्प्रकारः। यतः शरीरम् अतः तत्प्रकारतैकस्वभावः। शरीरत्वं नाम तदधीनप्रवृत्तिकत्वं स्वीक्रियते सुलभतया। शरीरलक्षणं भगवता वक्ष्यते, शरीरलक्षणं भगवता वक्ष्यते, सामान्यतः स्वीक्रियते। शरीरत्वं नाम तदन्तर्यामिकत्वं स्वीक्रियते। यतः तदन्तर्यामिकत्वं जीवस्य तदेव तत्प्रकारतैकस्वभावत्वं। तत्प्रकारतैकस्वभावत्वं नाम अर्थः पूर्वमेव उक्तः। तद्विना प्रतीतिर्नास्ति इत्यर्थः। तद्विना प्रतीत्यभावः एव तत्प्रकारतैकस्वभावत्वशब्देन विवक्षितः। तथा च यत्र यत्र जीवनुद्देशः वर्तते तत्र तत्र परमात्मपर्यन्तम् अस्माभिः स्वीकर्तव्यम्। एवञ्च तत्त्वमसि इत्यत्र त्वमिति जीववाचकशब्दः परमात्मानमेव आचक्षते, परमात्मानमेव आचष्टे इति स्वीकर्तव्यम्। इदानीं प्रश्नः, तर्हि जीवब्रह्मणोः ऐक्यं यदि तया उच्यते तर्हि जीवगता दोषाः परमात्मानं स्पृशेयुः। तत्र उच्यते अस्माभिः जीवब्रह्मणोः एतादृशं तादात्म्यम् उच्यते शरीरीभावनिबन्धनम्। शरीरीभावनिबन्धनतादात्म्यं नाम अन्तर्यामित्वरूपमेव। एवञ्च जीववाचकशब्दः जीवान्तर्यामिणम् अभिधत्ते इति कृत्वा जीवगताः दोषाः परमात्मानं न स्पृशन्ति। यथा शरीरगताः बालत्व युवत्वादयः दोषाः शरीरगताः आत्मानं न स्पृशन्ति। अस्माकम् आत्मा अणुः बालः भवति वा? अत्यन्तं वृद्धः कश्चिदस्ति, तस्य आत्मा वृद्धो वा? तथा किमपि नास्ति। शरीरगता बालत्व युवत्वादयः दोषाः शरीरिणं न स्पृशन्ति। एवञ्च तत्त्वमसि इत्यत्र तत्पदं जगत्कारणभूतं तदैक्षत इत्यादिना लब्धं सत्यसङ्कल्पं सर्वकल्याणगुणाकरं निरस्तसमस्तहेयगन्धं परमात्मानम् आचष्टे। त्वमिति च तमेव सशरीरजीव शरीरकम् आचष्टे इति सामानाधिकरण्यं मुख्यवृत्तम्। अत्र केचित् अंशाः उक्ताः। ते अस्य विचारस्य उपसंहाररूपाः पञ्चविषयाः उक्ताः। इदं सामानाधिकरण्यं मुख्यवृत्तम्। अतः गौणं सामानाधिकरण्यम् अस्माभिः न उच्यते। माध्वादिभिः उच्यते तादृशसामानाधिकरण्यम् अस्माकं मते नास्ति। प्रकरण अविरोधः अद्वैतिनां मते
प्रकरणविरोधः भवति। अद्वैतिनां मते प्रकरणविरोधः भवति। अस्मिन् प्रकरणे जगत्कारणत्वं परमात्मना उक्तं, जगत्कारणत्वं तदनुबन्धितया सर्वज्ञत्वादिकं सर्वम् उक्तं, शाब्दिकम् आर्थिकं च लब्धम्। एतत् सर्वं परित्यज्य निर्विशेषत्वम् उच्यते इत्युक्तौ प्रकरणविरोधः, सर्वश्रुति अविरोधः। यदि तत्त्वमसीति अत्र कथितमिति कृत्वा जीवब्रह्मणोः सामानाधिकरण्येन ऐक्यम् उच्यते, निर्विशेषत्वम् उच्यते इत्युक्तौ प्रकरणान्तरे शाखान्तरे च उक्तानां श्रुतीनां विरोधः भवति। तत्र तु भेदः प्रपञ्चितः। चतुर्थः विषयः, ब्रह्मणि निरवध्ये कल्याणैकताने अविद्यादिदोषगन्धाभावश्च शरीरशरीरीभावेन ऐक्यम् अस्माभिः प्रतिपादितमिति कृत्वा सर्वकल्याणगुणाकरे भगवति अविद्यादिदोषगन्धाभावश्च प्रतिपाद्यते। अविद्यादिदोषगन्धाभावश्च प्रतिपादितः। एवं चत्वारः विषयाः अत्र उक्ताः। मया पञ्चविषयाः इत्युक्तं, चत्वारः विषयाः अत्र उपसंहाररूपेण उक्ताः। अस्य विचारस्य उपसंहारः एवं क्रियते। अतः सामानाधिकरण्येन जीवात् अन्यत्वमेव परमात्मनः लभ्यते इति कृत्वा विज्ञानमयात् अन्यः आनन्दमय परमात्मा इति लभ्यते। अर्थः इदं सामानाधिकरण्यं मम मते एव उपपद्यते। तत्र अद्वैतिच्छायया पूर्वपक्षः कृतः। तत्त्वमसि इत्यादि सामानाधिकरण्यनिर्देशात् जीवब्रह्मणो ऐक्यं वक्तव्यमिति। तत्र उच्यते इदं सामानाधिकरण्यं शरीरशरीरीभावे एव सङ्गच्छते, तच्च सामानाधिकरण्यं मुख्यमेव। एतादृशप्रकरण अविरोधादि परामर्श क्रियते चेत् सामानाधिकरण्यं मुख्यतया जीवभिन्न परमात्मस्वीकारे एव सङ्गच्छते इति कृत्वा विज्ञानमय जीवात् अन्यः आनन्दमय परमात्मा। यदुक्तं तस्यैष एव शारीरात्मा इति आनन्दमयस्य शारीरत्वश्रवणात् जीवादन्यत्वं न सम्भवति इति। अत्र आनन्दमयोऽभ्यासाय सूत्रस्य अन्तिमः विषयः अत्र उच्यते। परन्तु अयं प्रश्नः आरम्भे कृतः। शारीरत्वश्रवणात् शारीरो जीवः किल, अतः आनन्दमयः जीव एव इति प्रश्नः कृतः। तत्र प्रसक्तानुप्रसक्ततया अन्ये विषयाः चर्चिताः। शारीरत्वश्रवणात् जीव एव आनन्दमयः इति प्रश्नस्य समाधानं तु नोक्तं। तत्र विस्तरेण वदति ग्रन्थकारः, तस्य एष एव शारीरात्मा इति आनन्दमयस्य शारीरत्वं श्रूयते इति जीवादन्यत्वम् आनन्दमयस्य न सम्भवति इति प्रश्नः। तत्र समाधानं वदति, अस्मिन् प्रकरणे तस्यैष एव शारीरात्मा यः पूर्वस्य इति सर्वत्रापि परमात्मनः एव शारीरत्वं श्रूयते। अन्नमय प्राणमय मनोमय विज्ञानमयादिषु सर्वत्रापि तस्यैष एव शारीरात्मा यः पूर्वस्य इत्यस्ति। तस्य एष एव शारीरात्मा यः पूर्वस्य आत्मा इति कथनेन सर्वत्रापि एकः एव आत्मा उक्तः, सः परमात्मैव। कथम् इति चेत् पश्यतु, तस्माद्वा तस्मादात्मना आकाशसम्भूतः इति सृज्यवर्गः सर्वोऽपि उक्तः। तस्य सर्वस्यापि सृज्यवर्गस्य कारणं किम्
तस्माद्वा एतस्मात् इत्युक्तं ब्रह्मैव ब्रह्मविदाप्नोति परं सत्यं ज्ञानमनन्तं ब्रह्म इत्यादिकम् उक्त्वा तस्माद्वा एतस्मात् आत्मनः इत्युक्तत्वात् सज्जवर्गस्य सर्वस्यापि पूर्वोक्तः आत्मा परमात्मा कारणम् इति लब्धम्। अयञ्च परमात्मा प्रज्ञात जीव व्यतिरेकः इत्युक्तम्। कथम् इति चेत् आकाशादिसृज्यवर्गस्य सर्वस्यापि परमकारणत्वेन उक्तः सः परमात्मा परब्रह्म आत्मत्वेन उपदिष्टः वर्तते इति। तद्व्यतिरिक्त आकाशादीनां सर्वेषाम् अन्नमयपर्यन्तानां ब्रह्मशरीरत्वम् अवगम्यते। इदं कथम् अवगम्यते पश्यतु। तत्र तस्माद्वा एतस्मात् आत्मना आकाशसम्भूतः इत्यस्ति। आकाशादिकं लब्धं, परन्तु घटपटादयः सर्वेपि कुतः लब्धाः इति चेत् ततः परं जीवस्य शरीरादिसृष्टिः अपेक्षिता। तत्र अन्नाद्वै प्रजाः प्रजायन्ते आकाश पृथिवीश्वताः इत्यादिकमस्ति किल। तत्र सृष्टिकथनकाले जीवस्य करणकळेबरादिकं सृष्टमिति लभ्यते। करणकळेबरादिकं सृष्टमिति लभ्यते। आत्माकाशसम्भूतः इत्यत्र आकाशादेः सृष्टिः उक्ता। तदनन्तरं करणकळेबरादि सृष्टिः अपि लभ्यते। एतत् सर्वं तत्र एतत् सर्वं जीवात् परमात्मनः भिन्नत्वाभावे भवति। विज्ञानमयात् अन्योन्तरात्मा आनन्दमयः इत्यत्र जीवभिन्नत्वं परमात्मनः लभ्यते वा न वा इति प्रश्नः अधिगमस्य। समाधानं किम् उक्तं भवता? लभ्यते इत्युक्तं। विज्ञानमयो जीवः तद्भिन्नत्वं लभ्यते इति भवता उक्तम्। अत्र प्रश्नः क्रियते, तत्र लभ्यते चेदपि आत्मनाकाशसम्भूतः इत्यारभ्य जीवस्य करणकळेबरादिसृष्टिस्थले प्रज्ञातजीवव्यतिरेकस्य परस्य ब्रह्मणः इति कथनं भगवतः कथं सङ्गच्छते? केन अभिप्रायेण भाष्यकारेण प्रज्ञातजीवव्यतिरेकः इत्युक्तं किल। इति चेत् आत्माकाशसम्भूतः इत्यारभ्य अग्नेरापः अद्यपृथिवी पृथिव्या ओषधया ओषधिभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषोऽन्नरसमयः तस्यैषे शारीर आत्मा इत्यस्ति। ओषध्यादीनां सृष्टिः अत्र उक्ता। इयं सृष्टिः जीवकर्तृका न भवति। जीवकर्तृका न भवति। अतः प्रज्ञातजीवव्यतिरेकत्वं परमात्मनः ज्ञायते वा? इयं सृष्टिः जीवकर्तृका न भवति। आकाशादिसृष्टेः अनन्तरं जीवस्य करणकळेबरासृष्टिः। आकाशादिसृष्टिः
जीवकर्तृका कथं भवति इदानीं जीवस्य कर्तृत्वं नोक्तं किल जीवः कर्णकळेबरादिमान् भवति चेदेव आकाशादिकं स्रष्टुं शक्नोति कर्णकळेबरादिकं आकाशसृष्टे अनन्तरम् उक्तं तदनन्तरं कर्णकळेबरादिमान् जीवः कथम् आत्माकाशसम्भूता इत्यत्र आत्मशब्दवाक्यः भवितुमर्हति इदं मनसि निधाय भगवता भाषितं प्रज्ञातजीवव्यतिरेकस्य परस्य ब्रह्मणः इति तत्र तद्व्यतिरिक्त आकाशादीनाम् अन्नमयपर्यन्तानां तच्छरीरत्वम् अवगम्यते भगवच्छरीरत्वम् अवगम्यते श्रुत्यन्तरे पश्यतु यस्य पृथ्वी शरीरं यस्य आपशरीरं यस्य तेजश्शरीरं यस्य वायुशरीरं यस्य आकाशशरीरं यस्य अक्षरं शरीरं यस्य मृत्युः शरीरं मृत्युशब्देन तमः अभिधीयते अचित् समष्टिः एष सर्वभूतान्तरात्मा अपहतमात्मा दिव्यो देव एको नारायणः इति सुबालश्रुत्या सर्वतत्त्वानां परमात्मशरीरत्वं स्पष्टम् अभिधीयते तथा च तस्माद्वाय तस्मादात्मनः इत्यत्रैव अन्नमयस्य परमात्मैव आत्मा इति लब्धम् प्राणमय प्रकरणे किमुक्तं तस्यैषैव शारीर आत्मा यः पूर्वस्य अन्नसमयस्य यः आत्मा सः एव एषः शारीर आत्मा इत्युक्तम् एवं मनोमयविज्ञानमययोरपि शारीरः आत्मा यः पूर्वस्य तस्य एष एव इत्युक्तौ यः प्रकृतः अन्नमयस्य शारीरः आत्मा स एव परं दृष्टम् आनन्दमयस्थले असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेत् वेद सन्तमेनन्ततो विदुः तस्यैष एव शारीर आत्मा यः पूर्वस्य तत्कथम् आनन्दमयः इति परमात्मा तस्यैष एव शारीरात्मा तस्य आनन्दमयस्य एष एव शारीरात्मा पूर्वोक्तः एव शारीरात्मा एषः न बुद्धिस्थः यः पूर्वस्य आनन्दमयस्य शारीरात्मा कः चेत् पूर्वस्य यः शारीरात्मा विज्ञानमयस्य यः शारीरात्मा स एव आनन्दमयस्यापि शारीरात्मा इत्युच्यते ज्ञायते वा तत् कथं सङ्गच्छते आनन्दमयः एव परमात्मा इत्युच्यते तस्य कथम् आत्मान्तरं स्यात् इति चेत् तत्र वदति विज्ञानमयस्य पूर्वोक्तया रीत्या परमात्मैव शारीरः आत्मा इति ज्ञातम् तदनन्तरं विज्ञानमयस्य यः शारीर आत्मा स एव आनन्दमयस्यापि शारीरात्मा इत्युक्ते आनन्दमयस्य अनन्याधारत्वम् उक्तं वर्तते अनन्याधारत्वं तत्र अनन्यात्मत्वं पतिं विश्वस्य आत्मेश्वरम् आत्मेश्वरत्वम् उक्तं किल तदेव अत्र उच्यते आनन्दमयः परमात्मा इति कथं ज्ञातम् अभ्यासावगत परमात्मभावस्य आनन्दमयोऽभ्यासात् अभ्यासेन परमात्मभावः आनन्दमयस्य अवगतः सः आनन्दमयः परमात्मा तस्य आत्मा कः इति चेत् स्वयमेव अनन्यात्मत्वं तत्र शास्त्रम् उपनिषत् सर्वत्र तथा वदति भूमाधिकरणेऽपि एवमेव वदति स्वे महिम्नि प्रतिष्ठितः तत्र सर्वे पदार्थाः भगवति प्रतिष्ठिताः आत्मा कुत्र प्रतिष्ठितः स्वे महिम्नि प्रतिष्ठितः एवञ्च स्वव्यतिरिक्त चेतनाचेतन वस्तुजातं स्वशरीरमिति स एव निरुपाधिक शारीर आत्मा
स्वव्यतिरिक्त चेतना चेतन वस्तुजातं स्वशरीरमिति स एव निरुपाधिक शारीर आत्मा अत एव इदं ब्रह्माधिकृत्य प्रवृत्तं शास्त्रं शारीरकम् इत्यभियुक्तैः अभिधीयते। शाङ्करमते शारीरकमीमांसा इत्युच्यते। शारीरकमीमांसा इत्यस्य कोऽर्थः? शरीरे भवः शारीरः जीवः, जीवाभिन्न परमात्मा प्रतिपादकमिदं शास्त्रं शारीरकमित्यैरुच्यते। अस्माकं सिद्धान्ते यथा नास्ति, तत्र मुख्यतया शारीरः परमात्मा, स्वव्यतिरिक्त चेतना चेतन वस्तुजातं स्वशरीरम् इति स एव निरुपाधिक शारीरः। इदं तु भवद्भिः ज्ञातव्यम्। वेदान्तसूत्रेषु शारीरशब्दः जीवपरः, कुत्रापि सूत्रेषु शारीरशब्दः परमात्मपरः नास्ति। ज्ञायते वा? वेदान्तसूत्रेषु शारीरशब्दः जीवपरः एव। परन्तु शास्त्रं शारीरकम् इत्युच्यते किल, तत्र शारीरशब्दः परमात्मा। सर्वशरीरकत्वं तस्य भवति, निरुपाधिक सर्वशरीरत्वं परमात्मनः। शारीरं खायति इति, शारीरं स्तौति अथवा शारीरं प्रतिपादयति इति शारीरकम् इदं शास्त्रम्। अभियुक्तः अभियुक्तः कः इति चेत् भगवद्बोधायनादयः इति कृतप्रकाशिकायां उक्तमस्ति। अतः विज्ञानमयः जीवात् अन्ये परमात्मा आनन्दमयः इति प्रथमसूत्रार्थः जातः। ततः परं तत्र पृच्छति, आनन्दमयः जीवात् अन्यः न भवति। तत्र मयट् प्रत्ययः श्रूयते। मयट् प्रत्ययस्य मयड्वैतयोः इति प्रकृत्य नित्यं वृद्धशरादिभ्यः इति विकारार्थे मयट् स्मर्यते इति। अत्र अपेक्षितव्याकरणं श्रुतप्रकाशिकायामेव वर्तते। मयट् वा एतयोः तस्य विकारः अवयवे च प्राण्योषधि वृक्षेभ्यः, तस्य विकारः अवयवे च प्राण्योषधि वृक्षेभ्यः इति प्रकृतयोः विकारावयवयोः इति तस्य अर्थः। मयट् वा एतयोः विकार अवयवयोः इति प्रकृत्य इत्यारभ्य तस्मिन् अर्थे वर्तते तस्य विकारः अवयवे च प्राणि ओषधिवृक्षेभ्यः, प्राण्यवयवः ओषध्यवयवः वृक्षावयवः, तत्र मयट् प्रत्ययः भवति। तत्र मयट् प्रत्ययः भवति। तत्र विकारार्थे अवयवार्थे च मयट् भवति। प्राग्दीव्यतः अण् इति अधिकारसूत्रम्। तत्र प्राग्दीव्यतः अण्, दीव्यति धातुः अस्ति, प्राग्दीव्यतः अण् इति अधिकारसूत्रम्। विकारार्थे अवयवार्थे च वृद्धसंज्ञानां शरादिगणान्तर्गतानां च मयडेव भवति, न अण् प्रत्ययः इति अपवादः। नित्यं वृद्धशरादिभ्यः, वृद्धशरादिभ्यः वृद्धशब्दाः वृद्धसंज्ञाः केचित् शब्दाः, शरादिगणान्तर्गताः केचित् शब्दाः, तेषां शब्दानां मयडे भवति, अण् प्रत्ययः न भवति इति अपवादः क्रियते।
अपवादः क्रियते। आनन्दशब्दः शरादिगणे नान्तर्गतः। नित्यं वृद्धशरादिभ्यः इत्युक्ते शरादिगणे आनन्दशब्दः नान्तर्गतः, परन्तु वृद्धशब्दः वृद्धिर्यस्याचामादि तत् वृद्धं यस्य शब्दस्य आदौ वृद्धिः वर्तते, वृद्धिरादैच् आद् ऐच् आकारः ऐकारः औकारश्च वृद्धिः इति संज्ञां भजते। आनन्दः इत्यत्र आ इत्यस्ति किल, यस्य शब्दस्य अचाम् आदिः अच् वृद्धिः भवति तस्य शब्दस्य वृद्धम् इति नाम, वृद्धम् इति संज्ञा। आनन्दशब्दस्य प्रथमवर्णः अ, स च वर्णः वृद्धिः किल, अतः आनन्दशब्दः वृद्धः। तथा च तत्र नित्यं मयडेव भवति इत्युक्तम्। विकारार्थे मयट् भवति इति। वृद्धश्चायम् आनन्दशब्दः इति मूले वर्तते। तत्र पृच्छति प्राचुर्येऽपि मयड् अस्ति किल, तत्प्रकृतवचने मयट्, तत्प्रकृतवचने मयट् इति। तत्र प्रकृतम् इत्यस्य अर्थः तत्रैव लिखितः वर्तते, पश्यामः। तत्प्रकृतवचने मयट् इति सूत्रम्। तेन सूत्रेण प्राचुर्यार्थे मयट् भवति। प्राचुर्यार्थे मयट् भवति इति शङ्का कृता। यथा अन्नमयो यज्ञः, अन्नप्रचुरः यज्ञः, स एवायं भविष्यति आनन्दप्रचुरः। आनन्दविकारः इति अर्थः कुतः क्रियते इति चेत् तत्र तत्प्रकृतवचने मयट् इत्यस्ति किल, तत्र तत्प्रकृतवचने इत्यस्य अर्थवर्णनम् एवं वर्तते। प्रकृतं प्रकर्षेण प्रचुरम् इत्यर्थे प्रकृतम् इति प्रयुक्तम्। तत्र प्रकृतं तत्प्रकृतवचने मयट् इत्यस्ति किल, प्रकृतम् इत्यस्य प्राचुर्येण प्रस्तुतम् उच्यते। भावप्रकाशिकायाम् अग्रे वर्तते। प्रकृतं प्राचुर्येण प्रस्तुतम् उच्यते। अत्र इति प्रकृतवचनम् सप्तम्यर्थे प्रत्ययः इत्युक्ते इति भावप्रकाशिकायाम् अग्रे वर्तते। प्राचुर्येण प्रस्तुतं प्रकृतम्। किमर्थं मया सा पङ्क्तिः पठिता इति चेत् तत्प्रकृतवचने इत्यत्र प्रकृतशब्दस्य प्रचुरार्थकत्वं कुत्र इति चेत् प्राचुर्येण प्रस्तुतं, प्रकृतम् इत्यस्य प्रस्तुतम् इत्येव अर्थः। प्राचुर्येण यद् प्रस्तुतं तस्मिन् अर्थे यः पदार्थः प्राचुर्येण प्रस्तुतः, आनन्दः प्रचुरतया यदि प्रस्तुतः तदानीं प्राचुर्यार्थे मयट् भवति, आनन्दप्रचुरः। तत्र वदति अन्नमयः इति उपक्रमे विकारार्थत्वं दृष्टम्। अन्नमयः, प्राणमयः, मनोमयः इत्यत्र उपक्रमे विकारार्थत्वं दृष्टम्। अग्र्यप्रायन्यायः, अग्र्यप्रायन्यायः इति।
अग्र्यप्रायन्यायो नाम मीमांसान्यायः अयम् उपांशुयाजाधिकरणे प्राये वचनाच्च इति सूत्रम्। उपांशुयाजाधिकरणे उपांशुव्याजः इति मध्यमः यागः। पौर्णमास्यां यागत्रयं कर्तव्यम्। तत्र उपांशुयाजः इति मध्यमः यागः। तत्र विष्णुवादिदेवताकाः भिन्नभिन्नयागाः विधीयन्ते इति पूर्वपक्षः। त्रयाणां यागानां उपांशुयागः इति नामकरणं वा इति दृष्ट्वा समाधानमुक्तम्। उपांशुयागः इति याग एव, यागस्य नामधेयम्। तत्र विष्णुरूपांशयष्टव्यः प्रजापतिरूपांशयष्टव्यः इत्यत्र यागाः विधीयन्ते इति न इति कथनकाले तत्र हृदयं तत्र एवं वाक्यमस्ति। उपांशुयागः यागद्वयमध्ये पठितः वर्तते। तादृशम् एकं वाक्यं मध्ये जुह्वते। यागद्वय मध्ये आग्नेययागस्य हृदयम् उपांशुयागः इत्यादिरीत्या किञ्चित् वाक्यं वर्तते। तत्र अग्र्यप्रायन्यायः, अग्रे आग्नेयः पठितः, तदनन्तरं पठितः एवम् उपांशुयागः अपि यागे एव, यागे एव इति उच्यते। तत्र एकं वाक्यमस्ति। चित्रे प्रथमतः कश्चित् पदार्थः दृष्टः, तदनन्तरं दृश्यमानाः सर्वेपि तादृशा एव इति। कश्चित् गोष्ठ्यां ब्राह्मणो दृष्टः, तदनन्तरम् उक्ताः सर्वेपि ब्राह्मणा एव। अग्र्यप्रायन्यायः इत्युच्यते। उपांशुयाजाधिकरणे अयं न्यायः शिक्षितः द्वितीयाध्याये पुरीमीमांसायाम्। उपक्रमे यथा दृष्टं तथैव अनन्तरमपि अनुवर्त्यते चेत् अग्र्यप्रायन्यायः। उपक्रमे तावत् विकारार्थत्वं दृष्टम् अन्नमयः इत्यत्र, तदनुसारेण आनन्दमयः इत्यत्रापि वक्तव्यं, विकारार्थत्वं वक्तव्यम्। अतः औचित्यात् अस्यापि विकारार्थत्वमेव, उपक्रमविरोधः न कर्तव्यः, तदेव औचित्यम्। किञ्च प्राचुर्यार्थत्वं स्वीक्रियते चेदपि जीवादन्यत्वं न सिद्ध्यति। कुतः? आनन्दप्रचुरः इत्युक्तौ तस्य दुःखम् अल्पमिति लभ्यते, तर्हि जीव एव किल। आनन्दस्य प्राचुर्यं दुःखस्य अल्पत्वम् अवगमयति इति। दुःखमिश्रत्वमेव हि जीवत्वम्, अतः औचित्यप्राप्त विकारार्थत्वमेव युक्तम्। किञ्च लोके मृण्मयं हिरण्मयं दारुमयम् इत्यादिषु वेदे च पर्णमयी जुहुः शमीमय्य शुचः दर्भमयी रशना भवति इत्यस्ति। इत्यादिषु मयटः विकारार्थे प्रयोग बाहुल्यात् स एव प्रथमतरं धियमधिरोहति। तत्र प्रथमतरम् इति तरप्रत्ययेन अवयवार्थात् त्यक्तः। मयद्वैतयोः इत्यत्र विकारार्थत्वं स्वीक्रियते, विकारार्थत्वम् अवयवार्थत्वं च उक्तं। तयोः मध्येपि प्रयोगबाहुल्यं विकारार्थे एव वर्तते इति कृत्वा स एव विकाररूप अर्थः एव प्रथमतरं धियम् अधिरोहति। जीवस्य च आनन्दविकारत्वम् अस्त्येव। आनन्दविकारत्वं जीवस्य कथं भवति इति प्रश्नः। भवता आनन्दविकारः इति अर्थवर्णनं क्रियते, आनन्दमयः इत्यस्य सः अर्थः जीवे अन्वेति वा इति चेत्
तस्य स्वतः आनंद रूपस्य सतः संसारित्वावस्था तद्विकारे एव सः आनंद स्वरूपः संसारे संसारी काचित् अवस्था वर्तते आनंद विकारः एव भवति स्वतः आनंद स्वरूपः सः दुःखित्वावस्था वर्तते दुःखित्वावस्थैव किं भवति आनन्दमयत्वम् आनन्दविकारः इत्युच्यते अतः विकारवाचिनः मयट् प्रत्ययस्य श्रवणात् आनन्दमयः जीवात् अनतिरिक्त इति विकारशब्दात् तदेतद् अनुभाष्य परिहरति तदेतद् एतादृश पूर्वपक्षजातम् अनुभाष्य अनूद्य परिहरति भगवान् बादरायणः विकारशब्दात् विकारवाचि मयट् प्रत्ययश्रवणात् नेति चेत् आनन्दमयः परमात्मा न इति चेत् न प्राचुर्यात् ब्रह्मणि आनन्दप्राचुर्यं वर्तते प्राचुर्यादित्यस्य आनन्दप्राचुर्यादित्यर्थः इत्यस्य ब्रह्मणि आनन्दप्राचुर्यादित्यर्थः ब्रह्मणि आनन्दप्राचुर्यात् ब्रह्मैव आनन्दमयशब्दार्थः भवितुमर्हति तथा प्राचुर्यार्थे च मयटसम्भवात् ब्रह्मणि आनन्दप्राचुर्यमस्ति प्राचुर्यार्थे च मयटसम्भवः वर्तते तत्र शतगुणितोत्तरक्रमेण अभ्यस्यमानस्य आनन्दस्य जीवाश्रयत्वं तु न सम्भवति अयं ब्रह्माश्रयः आनन्दः इति निश्चयः सम्यक् ज्ञातव्यं तत् शतगुणितोत्तरक्रमेण अभ्यस्यमान आनन्दः ब्रह्मणि भवति इति कथनेन आनन्दमयशब्दः आनन्दस्वरूपरः न आनन्दाश्रयपरः आनन्द आश्रयपरः ब्रह्मणि वर्तते अयम् आनन्दः ब्रह्माश्रयोऽयम् आनन्दः इति भगवद्भाष्यकारस्य वचनम् आनन्द इति निश्चिते सति तस्मिन् ब्रह्मणि विकार असम्भवात् तस्मिन् ब्रह्मणि विकारः न सम्भवति इति कृत्वा प्राचुर्येऽपि मयद्विति सम्भवाच्च आनन्दमयः परं ब्रह्मेति आनन्दमयः परं ब्रह्म भवति प्राचुर्येऽपि मयद्विति सम्भवाच्च आनन्दमयः परं ब्रह्म इति ज्ञायते वा औचित्यात् प्रयोगप्रौढ्या च मयटः विकारार्थत्वम् अर्थविरोधात् सम्भवति भवता किमुक्तम् औचित्यं वर्तते उपक्रम अविरोधरूप औचित्यम् अस्ति इत्युक्तम् प्रयोगप्रौढिः वर्तते इत्युक्तम् प्रयोगबाहुल्यम् अस्ति इत्युक्तम् एतदुभयमपि अर्थविरोधात् न सम्भवति तत्र आनन्दमये जीवत्वं न सम्भवति विकारत्वं तु न सम्भवति अर्थविरोधः वस्तुविरोधः आनन्दमये जीवत्वं विकारत्वं च न सम्भवति मयटः विकारार्थत्वम् अर्थविरोधात् न सम्भवति ज्ञातं वा किञ्च औचित्यम् अस्ति इति भवता उक्तं किल इदम् औचित्यं प्राणमये एव परित्यक्तम् औचित्यम् अस्ति इति भवता उक्तम् इदम् औचित्यम् उपक्रम अनुरोधः प्राणमयाय तावत् मयट स्वार्थिकः इत्युक्तं किल जिज्ञासादिकम् आरभ्य इदमुच्यते यन्मयं तु जगत् सर्वम् इत्यत्र मयट् प्रत्ययः प्राणमयादिवत् स्वार्थिकः औचित्यं प्राणमये परित्यक्तं तत्र विकारार्थत्व असम्भवात् अतः तत्र पञ्चवृत्तेः वायोः प्राणवृत्तिमत्तामात्रेण प्राणमयत्वम् पञ्चवृत्तिः वायुः तस्य प्राणाख्या वृत्तिः वर्तते तादृशवृत्तिः वर्तते इति कृत्वा प्राणमयत्वम् प्राणापानादिषु पञ्चसु वृत्तिषु प्राणवृत्तेः प्राचुर्यात् वा अथवा स्वार्थिकत्वं मास्तु पञ्चसु वृत्तिषु प्राणस्य प्राचुर्यं वर्तते इति कृत्वा प्राणवृत्तिः प्रचुरा इति कृत्वा वायुः प्राणमयः इति प्राणापानादिषु पञ्चसु वृत्तिषु
प्राणाख्यवृत्तिः प्राणवृत्तिः प्रचुरा प्राणवृत्तिः प्रचुरा इति कृत्वा प्राणमयः इत्युक्तम् न च प्राचुर्ये मयट् प्रत्ययस्य प्रौढिर्नास्ति तत्र उक्तं प्राचुर्ये मयट् प्रत्ययस्य प्रौढिः नास्ति इति भवता उक्तं तदपि नास्ति अन्नमयो यज्ञः शकटमयी यात्रा इत्यादिषु प्राचुर्ये मयट् प्रत्ययः वर्तते अत्र प्राणवृत्ति मात्रेण इति पङ्क्तिरस्ति किल प्राणवृत्ति मत्ता मात्रेण प्राणमयत्वम् इति एकः पक्षः प्राणवृत्तेः प्राचुर्याद्वा प्राणमयः इति अपरः पक्षः श्रुतप्रकाशिकायाम् उक्तं मयट् प्रत्ययः प्राचुर्येण सह सम्बन्धम् अभिदधाति तथा च किम् आयाति प्राणमयः इत्यत्र प्राणवृत्तिप्रचुरः इत्यर्थः अस्तु अत्र श्रुतप्रकाशिकायां तत्र योजनाद्वयस्यापि उपादानं वर्तते तत्र योजनाद्वयेपि मयट् प्रत्ययः प्राचुर्यार्थे एव भवति योजनाद्वयेपि मयट् प्रत्ययः प्राचुर्यार्थे एव भवति मया स्वार्थिकः इत्युक्तम् औचित्यं प्राणमये एव परित्यक्तं तत्र विकारार्थत्व असम्भवादिति पङ्क्तिव्याख्यानावसरे स्वार्थिकत्वं मया उक्तं श्रुतप्रकाशिकायाः परिशीलने योजनाद्वयेपि प्राचुर्यार्थत्वे उक्तं परन्तु प्राणमयः इत्यत्र स्वार्थिकत्वमिति पूर्वमुक्तमस्ति तत्र उपरि पश्यामः आनन्दप्राचुर्यं दुःखाल्पत्वम् अवगमयति इत्युक्तम् आनन्दप्रचुरत्वम् अस्ति इत्युक्तौ दुःखम् अल्पं वर्तते इति नावगम्यते दुःखाल्पत्वं तावत् प्रमाणान्तर अवधेयम् इतर सद्भाव असद्भावो प्रमाणान्तर अवधेयौ पश्यतु भगवान् आनन्दप्रचुरः इति ज्ञातम् भगवतः आनन्दप्रचुरत्वे सति दुःखाल्पत्वं वक्तव्यमिति नास्ति आनन्दप्राचुर्ये सत्यपि भगवान् दुःखरहिता भवितुमर्हति तस्य दुःखवत्वं प्रमाणान्तरेण अवधेयम् परन्तु अपादपात्मा इत्यादि श्रुतिः तस्य दुःखाभावमेव प्रतिपादयति एवञ्च आनन्दप्राचुर्यम् यदि ब्रह्मणि स्वीक्रियते तर्हि दुःखाल्पत्वम् आपद्यते एवञ्च दुःखमिश्रत्वं जीवस्यैव धर्मः इति कृत्वा जीवत्वं भवति इति भवता उक्तं तदयुक्तम् तत्र एतावदेव वक्तव्यं ब्रह्मानन्दस्य प्रभूतत्वम् अन्यानन्दस्य अल्पत्वम् अपेक्षते इति ब्रह्मानन्दस्य प्रभूतत्वम् अस्ति इत्युक्तौ अन्यानन्दः अल्पः इति ज्ञायते सजातीय अल्पत्वमे अपेक्ष्यते विजातीय अल्पत्वं तु नापेक्ष्यते तत्र स एको मानुषः आनन्दः इत्यादिना जीवानन्दापेक्षया ब्रह्मानन्दः निरतिशेषापन्नः इति उच्यते सजातीय अल्पत्वमे अपेक्षते विजातीय अल्पत्वं तु नापेक्ष्यते अत्र श्रुतप्रकाशिका द्रष्टव्या यदि सजातीय अल्पत्वं समानाश्रयं प्रतियोगी तद् व्याहतम् सजातीय अल्पत्वं समानाश्रयं यदि प्रतियोगी तदेव पङ्क्ति अस्ति समानाश्रयं प्रतियोगी तद् व्याहतम् यदि विजातीयं समानाश्रयं तद् प्रमाणान्तराधीन सद्भाव असद्भावम् आशयः सजातीय अल्पत्वम् उच्यते चेत् अल्पत्वस्य प्रतियोगी भवति किल आनन्दः सः समानाश्रयो वा किञ्चित् व्याहतम्
कुतः व्यागतम् अत्र प्रभूतः आनन्दः इत्युक्त्वा अत्र अल्पः आनन्दः इति कथने व्याहतिः भवति। विजातीयं समानाश्रयं तु इष्टमेव। विजातीयं समानाश्रयं चेत् विजातीयं समानाश्रयम् इत्युक्तौ दुःखाल्पत्वं समानाश्रयं चेत् जीवे वक्तुं शक्यते। आनन्दवति जीवे दुःखाल्पत्वं समानाश्रयं भवितुमर्हति। तत् प्रमाणसद्भाव असद्भावाधीनम्। अन्याश्रयमपि सजातीयं विजातीयं वा प्रतियोगी मानान्तरावधेयम्। अस्य आनन्दः ब्रह्मणः निरतिशयः वर्तते इति चेत् जीवे आनन्दः तत्र अस्ति वा न वा चेत् तत्र प्रमाणापेक्षा वर्तते। जीवे दुःखं विजातीयम् अस्ति वा न वा तत्र प्रमाणम् अपेक्षते। उच्यते तेजः प्रचुरः गभस्तिमान्। तेजः प्रचुरः गभस्तिमान् इत्युक्तौ तेजः प्राचुर्यस्य चन्द्रादिगतं सजातीय तेजोमान्द्यं प्रतियोगी। तेजः प्रचुरः गभस्तिमान् इत्युक्तौ इदं तेजः प्राचुर्यम् अस्ति किल, इदं तेजः प्राचुर्यं चन्द्रादिगतं यत् सजातीय तेजोमान्द्यं तदेव प्रतियोगी। तेजः प्राचुर्यं सूर्ये अस्ति, तत् प्रतियोगी मान्द्यं किं निष्ठं चन्द्रनिष्ठं। तत् सूर्यगतं न भवति व्याहतत्वात्। तिमिराल्पत्वं वर्तते वा इति चेत् तत् विजातीयं। तिमिराल्पत्वं तावत् तिमिराल्पत्वं तत्र प्रतियोगी न भवति। कुतः तत् प्रमाणबाधितं। सूर्ये तिमिर अल्पत्वं तमसः अल्पत्वं प्रमाणबाधितम्। इतरत् प्रमाणसिद्धं ज्ञायते वा। एवञ्च किम् अत्र उच्यते चेत् ब्रह्मणि आनन्दप्राचुर्यम् अस्ति इत्युक्तौ ब्रह्मणि दुःखाल्पत्वम् अस्ति इति वक्तुं न शक्यते। तत्र दुःखाल्पत्वं वक्तव्यं चेत् प्रमाणान्तरसापेक्षता वर्तते, प्रमाणान्तरं तत् बाधकं भवति। अत्र आनन्दः प्रचुरः वर्तते इत्युक्तौ अन्यस्मिन् पदार्थे आनन्दः अल्पः इति उच्यताम्। हानिर्नास्ति, अत्र आनन्दः अल्पः न भवति, अन्यत्र आनन्दः अल्पः भवितुमर्हति। अन्यत्र दुःखम् अल्पं वा अधिकं वा भवतु तत् प्रमाणमस्ति स्वीक्रियताम्। अत्र दुःखम् अल्पं वा अधिकं वा वर्तते तत्र प्रमाणम् अस्ति चेत् स्वीक्रियताम्, अन्यथा न स्वीक्रियताम्। अत्र महान् विचारः अर्वाचीनैः कृतः वर्तते। कोळियालं स्वामिभिः परपक्षनिराकृतिः इति एकः ग्रन्थः रचितः। अत्र महता वैभवेन व्याकरणसूत्राणां तत्र विचारः कृतः। अपेदीक्षितग्रन्थस्य खण्डनं कृतं परिमळे। अन्यत्र च न्यायरक्षामणौ अपेदीक्षितैः इदं भाष्यं खण्डितं वर्तते। तस्य सर्वस्यापि समाधानम् उक्तं वर्तते। ब्राह्मणप्रचुरो ग्रामः इत्युक्तौ केचित् अन्येभ्यः भवेयुः इत्यादिकं तत्र दृष्टान्तीकृतम्। अद्वैतविधि उच्यते प्रकृष्टप्रकाशः इत्युक्तौ तत्र अल्पत्वमपि ज्ञायते इत्यादिकं तत्र विचारितं वर्तते। तत् सर्वं तु ग्रन्थान्तरे चिन्तनीयम्। अत्रापि भावप्रकाशिकाकारैः किञ्चित् विचारितं वर्तते। अनन्तरं जीवस्य आनन्दविकारत्वं सम्भवति इति यदुक्तं तदपि न युक्तं। जीवः ज्ञानानन्दस्वरूपः, तस्य कथं विकारत्वं भवति। केनचित् आकारेण मृदः इव घटाद्याकारेण परिणामः सकलश्रुतिस्मृतिन्यायविरुद्धः। जीवस्य कथं विकारत्वं। जीवस्य आनन्दविकारत्वं नाम
दुःखित्वं संसारित्व अवस्था इति भवता उक्तं तदयुक्तम् इति वदति। जीवः ज्ञानानन्दस्वरूपः तस्य जीवस्य कथं विकारत्वं भवति? भवता तु जीवस्य ज्ञानं विक्रियते इत्युक्तं किल चेत् अस्माकं सिद्धान्ते संसारदशायां कर्मणा ज्ञानस्य आनन्दस्य च संकोचः स्वीक्रियते। तावता जीवस्वरूपस्य आनन्दस्य विकारः न स्वीक्रियते। यथा मृत् विक्रियते घटाद्यात्मना तद्वत् स्वरूपस्य विकारः अस्माभिः न स्वीक्रियते। अतश्च आनन्दमयः जीवादन्य परं ब्रह्म इत्युक्तम्। तद्धेतु व्यपदेशाच्च इति सूत्रम्। को ह्येवान्यात् ततः प्राण्यात् यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्दयाति इति। एषः आनन्दमयः एव जीवान् आनन्दयति इत्युक्तम्। आनन्दहेतुरयं व्यपदिश्यते। अतश्च आनन्दयितव्यात् जीवात् आनन्दयिता अयमन्य आनन्दमय परमात्मा इति ज्ञायते वा? तद्धेतु व्यपदेशाच्च तद्धेतुः आनन्दहेतुत्वं व्यपदेशाच्च इति व्याख्यानं कुर्मः। परन्तु भगवान् भाष्यकारः हेतुरयं व्यपदिश्यते इत्युक्तवान्। पङ्क्तिरपि अस्माभिः द्रष्टव्या। हेतुरयं व्यपदिश्यते इति भाष्यं। तद्धेतु व्यपदेशाच्च इत्यत्र हेतुत्वव्यपदेशात् इति सुलभतया भावप्रधाननिर्देशात्माभिः वक्तुं शक्यते। परन्तु हेतुरयं व्यपदिश्यते इत्युक्त्वा तद्धेतोर्व्यपदेशाच्च इति अर्थवर्णनमेव युक्तमिति मम भाति। भाष्यमुखे वर्तते। हेतुरयं व्यपदिश्यते इत्यस्ति तद्धेतोर्व्यपदेशात्। तद्धेतोः अन्यरूपेण व्यपदेशस्य हेतुः भवति। हेतुत्वेन व्यपदेशः सत्यं। हेतुत्वविशिष्टस्य अस्य व्यपदेशात् इति कुर्मः। का हानिः? भाष्यस्य अर्थः तत्र व्यपदेशादिति कुतः उच्यते इति चेत् प्रमाणप्रदर्शनार्थं। तद्धेतुत्वात् इति वक्तुं शक्यते किल? आनन्दहेतुत्वात् जीवानन्दहेतुत्वात् इति वक्तुं शक्यते किल? तच्छब्दस्य जीवानन्दः अर्थः जीवानन्दहेतुत्वात् इति वक्तुं शक्यते किल? कुतः तद् एवं व्यपदेशः इति श्रुतिप्रमाणं प्रदर्शयति। को हि एव अन्याद् इत्यस्य रक्षेदित्यर्थः। साधारणलक्षणम् अन्यादित्यनेन विवक्षितम्। प्राण्यादित्यनेन मोक्षदानं विवक्षितम्। अत्र श्रुतप्रकाशिकायाम् अस्ति अन्यात् प्राण्यादिति भोगापवर्गसुखहेतुत्वम् उक्तम्। एकत्र भोगहेतुत्वम् अपरत्र अपवर्गहेतुत्वं मोक्षहेतुत्वम् उक्तम्। इतश्च जीवादन्यः आनन्दमयः मान्त्रवर्णिकमेव च गीयते इति। सत्यं ज्ञानमनन्तं ब्रह्म इति मन्त्रवर्णोदितं ब्रह्मैव आनन्दमयः इति गीयते। मया पूर्वमेव उक्तं भवता सविधे। मन्त्रः मन्त्रवर्णः इत्यनयोर्भेदः। सार्थकं वाक्यं मन्त्रवर्णः। अत्र मन्त्रवर्णः वर्तते सत्यं ज्ञानमनन्तं ब्रह्म इति। मन्त्रवर्णोदितं ब्रह्मैव आनन्दमयः इति गीयते। तत्तु जीवस्वरूपात् अन्यत् परं ब्रह्म। अतः ब्रह्मविदाप्नोति परम् इति जीवस्य प्राप्यतया ब्रह्म निर्दिष्टं। प्रथमतः जीवस्य प्राप्यतया निर्दिष्टं ब्रह्मैव सत्यं ज्ञानमनन्तं ब्रह्म इत्युच्यते। प्राप्य प्राप्त्रोः परस्परं भेदः वर्तते। अतः जीवप्राप्यं ब्रह्म जीवात् भिन्नं। सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र तु यद् ब्रह्म उक्तं तदेव आनन्दमयः इत्युच्यते इति कृत्वा आनन्दमयः जीवादन्यः एव तदेषाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म इति। तत् ब्रह्म अभिमुखीकृत्य प्रतिपाद्यतया परिगृह्य स्वीकृत्य
ऋगेशा अध्येतृभिरुक्ता तदेशाभ्युक्ता तत् ब्रह्म अभिमुखीकृत्य एषा ऋक् अध्येतृभिरुक्ता ब्राह्मणोक्तस्य अर्थस्य वैशद्यम् अनेन मन्त्रेण क्रियते इत्यर्थः। ब्राह्मणोक्तं ब्राह्मणं किं ब्रह्मविदा आप्नोति परम् इति ब्राह्मणं तदुक्तस्य अर्थस्य वैशद्यम् अनेन क्रियते मन्त्रेण क्रियते। जीवस्य उपासकस्य प्राप्यं ब्रह्म तस्मात् विलक्षणमेव प्राप्यं तु विलक्षणमेव भवति स्वस्य स्वप्राप्यत्वं नास्ति स्वप्राप्ते साधनं च स्वयमिति स्वप्राप्ते साधनं च स्वयमिति वर्तते स्वप्राप्ते स्वयं साधनं सिद्धोपायः इति साधनं भवितुमर्हति परन्तु प्राप्यत्वं प्राप्तृत्वं च एकत्र न भवति। अनन्तरं च तस्माद्वा तस्मादात्मनाकाशसम्भूता इत्यारभ्य उत्तरोत्तरैः ब्राह्मणैः मन्त्रैश्च तदेव विशदीक्रियते। अतः जीवादन्यः आनन्दमयः। तत्र मान्त्रवर्णिकपदेन सत्यं ज्ञानवन्तं ब्रह्म इति वाक्यमुक्तं। तत्र जीवाद् विलक्षणं ब्रह्म उक्तं तदेव उत्तरोत्तरं तस्माद्वा तस्मादात्मनाकाशसम्भूतः अनन्तरम् अन्नरसमयः इत्यादि बहूनि वाक्यानि सन्ति किल आनन्दवल्यां सर्वैः वाक्यैः तदेव प्रतिपादितं जीवाद् विलक्षणं ब्रह्मैव प्रतिपादितम्। अत्र अस्तु मुक्तः आनन्दमयः भवितुमर्हति किल इति प्रश्नः। प्राप्यस्य उपासकात् भेदेन भवितव्यम् अहं स्वीकरोमि। उपासकात् प्राप्यः भिन्न एव भवेत् तत्र विप्रतिपत्तिः नास्ति अस्ति। तथापि तत् वस्तुन्तरमिति न वक्तव्यं जीवात् तद् तथापि न वस्तुन्तरं जीवात् मान्त्रवर्णिकं ब्रह्म किन्तु तस्यैव उपासकस्य निरस्त समस्त अविद्यागन्ध निर्विशेष चिन्मात्रैकरसं शुद्धं स्वरूपं तस्यैव उपासकस्य निरस्त समस्त अविद्यागन्ध निर्विशेष चिन्मात्रैकरसं शुद्धं स्वरूपं संसारित्वावस्थायां गतायां निरस्त समस्त अविद्यागन्धं निर्विशेष चिन्मात्रैकरसं स्वरूपमस्ति किल तदेव शुद्धं स्वरूपं तदेव सत्यं ज्ञानवन्तं ब्रह्म इति मन्त्रेण विशोध्यते। तदेव च यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति वाङ्मनसा अगोचरतया निर्विशेषम् इति गम्यते। अतस्तदेव मान्त्रवर्णिकमिति तस्मात् अनतिरिक्तः आनन्दमयः इति अत्र अतः उत्तरं पठति नेतरोमवृत्ते इतरः जीवशब्दाभिरप्यः परमात्मनः इतरः जीवशब्दाभिरप्यः यतः इतरः इत्युक्तौ कस्मात् इतरः इतरव्यपदेशात् हिताकरणादि दोषप्रसक्तिः इति सूत्रमस्ति अग्रेपि तत्र इतरस्य जीवस्य ब्रह्मभावोपदेशात् इति व्याख्यानं क्रियते। अत्रापि इतरशब्दः परमात्मनः इतरः इत्यर्थकः। मुक्तावस्थोऽपि न भवति मान्त्रवर्णिकः कुतः अनुपत्तेः तथाविधस्य आत्मनः तत्र विपश्चित्वं न भवति निरुपाधिकं विपश्चित्वं न विविधं पश्चित्चित्वं सर्वज्ञत्वं निरुपाधिकं न भवति। एतावत्कालपर्यन्तं संसारित्वावस्थायां सः असर्वज्ञः आसीत्। इदमेव हि निरुपाधिकं विपश्चित्वं सोकामयत बहुस्यान् प्रजायेयेति इति सत्यसङ्कल्पत्वप्रदर्शनेन विवरिष्यते। निरुपाधिकं विपश्चित्वं सोकामयत बहुस्यान् प्रजायेयेत। यः पुरुषः सङ्कल्पं कृत्वा बहुभवनसङ्कल्पं कृत्वा बहुभवनं प्राप्तवान् सः सर्वज्ञः एव भवति। तादृशविपश्चित्वं
जीवस्य कदापि न भवति। विविधं पश्यत् चित्तं विपश्चित्तं वृषोदरादित्वात् पश्चित् शब्दावयवस्य यत् शब्दस्य लोपं कृत्वा व्युत्पादितः विपश्चित् शब्दः। पश्यत् विपश्यत् विपश्यत् इति विपश्यत् विपश्चित् इति भवेत्। यत् शब्दस्य लोपः वृषोदरादीनि यथोपदिष्टम् वृषोदरादीनि यथोपदिष्टम् इत्यस्ति। वृषोदरादिगणे पठितः शब्दः तथैव स्वीकर्तव्यः। तत्र यत् शब्दस्य लोपः जातः। तस्य श्लोकः वर्तते किल, सिंहो वर्णविपर्ययात् हिंस इति भवेत्, सिंह इति जातम्। एवञ्च मुक्तस्य विपश्चित्वं यद्यपि सम्भवति, परन्तु तस्यैव आत्मना संसारदशायाम् अविपश्चित्वमपि अस्ति इति निरुपाधिकं विपश्चित्वं नोपपद्यते। अत्र कश्चित् स्वारस्यं किञ्चित् स्वारस्यं निरुपाधिकं विपश्चित्वम् अस्माकमेव अस्ति। निरुपाधिकं नाम स्वाभाविकं सम्पद्याविर्भावः स्वेन शब्दादिति सम्पद्याविर्भावः स्वेन शब्दादिसूत्रम् आगच्छति। अस्य जीवस्य स्वाभाविकस्वरूपस्य आविर्भावः मोक्षे उक्तः। विपश्चित्वम् अपि स्वाभाविकस्वरूपं किल, स्वाभाविक आकारः किल। इदानीं कर्मणा संकुचितः तस्य तत्र धर्मभूतज्ञानविशेषः इति कृत्वा सः एवं भवति। तावता निरुपाधिकत्वं गच्छति वा इति प्रश्नः। सत्यज्ञानमुच्यते निरुपाधिकसत्तायोगो नाम परिणामशेषेण तत्तदवस्थस्य सत्ता तावत् निरुपाधिकसत्ता निर्विकारत्वम् इति व्याख्यानं कृतं श्रुतप्रकाशिकाय तत्र। निरुपाधिकसत्तायोगी निर्विकारत्वम् इत्युक्तम्। अत्र किं भवति, निरुपाधिकम् इत्यस्य यदि स्वाभाविकम् इति अर्थवर्णनं क्रियते चेत् तत् स्वाभाविकत्वं वर्तते एव। तत्र वदति श्रुतप्रकाशिका, कर्मविशेष इन्द्रियाद्यनपेक्षत्वं निरुपाधिकत्वम् इति। अत्र निरुपाधिकत्वम् इत्यस्य स्वाभाविकत्वम् इति नार्थः। कर्मविशेष इन्द्रियाद्यनपेक्षत्वं, संसारदशायां कर्मविशेष इन्द्रियादि अपेक्षत्वस्य आसीत् किल, तदेव तत्र निरुपाधिकत्वभावशब्देन उच्यते। निर्विशेषजन्मात्रतापन्नस्य मुक्तस्य विविधदर्शनाभावात् सुतरां विपश्चित्वं न सम्भवति। अस्मद्रीत्या मुक्तस्य विपश्चित्वं न सम्भवति। अद्वैतमतरीत्या चिन्मात्रस्वरूपस्य ब्रह्मणः सुतरां विपश्चित्वं न सम्भवति। विपश्चित्वं तु ज्ञानाश्रयत्वं किल, ज्ञानस्वरूपस्य ज्ञानाश्रयत्वं कथं सम्भवति। निरुपाधिकविपश्चित्वं नाम सर्वदा निरुपाधिकविपश्चित्वं सर्वदा विपश्चित्वम् इत्यर्थः। कर्म इन्द्रियाद्यनपेक्ष विपश्चित्वम् इति अर्थवर्णनं कृतमस्ति श्रुतप्रकाशिकायां। कर्म इन्द्रियाद्यनपेक्ष विपश्चित्वं मुक्तस्य मुक्तिकाले अस्ति किल चेत् सर्वदा कर्मेन्द्रियाद्यनपेक्ष विपश्चित्वं नास्ति।